अद्य 24-2020 वर्षस्य डिसेम्बर् मासस्य 28 दिनाङ्कः गीतामास आचरणम् इदानीम् अत्र प्रचलन् अस्ति। अत्र मुम्बै मध्ये पवै मध्ये सहस्रमुखीषु संस्कृतम् इति कार्यक्रमस्य कार्यार्थम् अत्र गीतापाठनं च भवति। अत्र अस्माकं IIT बाम्बे भारतीय प्रौद्योगिकी संस्थानं मुम्बै मध्ये तत्र पवै मध्ये इदानीं गीतापाठनं भवति। नवमः अध्यायः, तदनन्तरं 12 अध्यायः, तदनन्तरं 13, 14, 15, तदनन्तरं 18 अध्यायेन वयं समापनं कुर्मः। 5:00 सायङ्काले आरम्भः जातः। 6:00 अत्र कार्यक्रमः भवति। तदनन्तरम् अर्धाहोरा अस्माकं वरिष्ठ ज्येष्ठ अत्र भ्राता अस्ति, तस्य नाम रामकृष्णमहोदयः, सः भाषणं दास्यति। अत्र इदानीं 20 जनाः आगत्य गीतापठनं कुर्वन्तः सन्ति। अत्र पवै पद्मावतीदेवीमन्दिरं तु बहु पुरातनमन्दिरमेव, देवीमन्दिरमेव। अत्र तटाकतीरे एव, पवै तटाकतीरे एव मन्दिरस्य स्थानम्। सर्वथा वर्तमानोऽपि पश्यन्ति अन्यसाङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये प्रतिवचानन्द शुद्धान्योपासते तेभ्यश्चमित्रेव नित्यं सतिपरायणाः यावस्सिद्धायते किञ्चित् सत्तं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञमो लोकम् समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्यं निश्यं च पश्यति स पश्यति समं पश्यति सर्वत्रं समवस्थितम् ईश्वरं न किमन्तस्त्यात्मानं ततो याति पराङ्गतिं प्रकृते च कर्माणि क्रियमाणानि सर्वशः यत् पश्यन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नायं गुणेषु कर्तारं यदा दृष्टान् पश्यति गुणेषुपरं वेति मद्भावमक्षोऽधिगच्छति गुणे आकाङ्क्षी च यदेन्द्रिये समुद्भवान् जन्ममृत्युञ्जरा निमित्तो पश्यते कैश्चित्स्त्रीतृकान्येषां तीर्थो भवति प्रभो किमाचारकथां चैतन्यं श्रीगुणाकुणां तिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तं च मोहमेव च पाण्डव न द्वेषि सम्प्रवृत्तानि अनुवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यावनाभिचाष्टे गुणा वर्तन्त इत्येवं यो वतिष्ठति नेकते समदुःखसु संस्वस्थः समलोष्टास् काञ्चन तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मनुसृति मानापमानयो तुल्या तुल्यो मित्राणि पक्षयो सर्वारङ्गपरित्यागी गुणातीतः उच्यते मां च यभिभजेन भक्तियोगेन सेवते